ओम श्री मात्रे महासरस्वत्यै नमः। श्री महासरस्वती स्तवम्। अश्वतर उवाच जगद्धात्रीमहं देवी मारिराधयिषुः शुभां स्तोष्ये प्रणम्य शिरसा ब्रह्मयोनिं सरस्वतीं सदसद्देवी यत्किञ्चिन्मोक्षवच्चार्थवत्पदं तत्सर्वं त्वय्य संयोगं योगवद्देवि संस्थितं त्वमक्षरं परं देवी यत्र सर्वं प्रतिष्ठितम् अक्षरं परमं देवी संस्थितं परमाणुवत् अक्षरं परमं ब्रह्मा विश्वं चैतत्क्षरात्मकं दारुण्यवस्थितो वह्निर्भौमाश्च परमाणवः तदा त्वयि स्थितं ब्रह्म जगच्छेदमशेषतः ओङ्काराक्षरसंस्थानं यत्तु देवी स्थिरास्थिरं तत्र मात्रात्रयं सर्वमस्ति यद्देवी नास्ति च त्रयो लोकास्त्रयो वेदास्त्रैविध्यं पावकत्रयम् त्रीणि ज्योतींषि वर्णाश्च त्रयो धर्मागमस्तथा त्रयो गुणास्त्रयः शब्दस्त्रयो वेदास्तदाश्रमाः त्रयः कालास्तथावस्थाः पितरो अहर्निषादयः एतन्मात्रात्रयं देवी तव रूपं सरस्वती विभिन्नदर्शिनामाद्या ब्रह्मणो हि सनातनाः सोमसंस्थाः विहिसंस्थाः पाकसंस्थाश्च सप्तयाः तास्त्वदुच्चारणाद्देवी क्रियन्ते ब्रह्मवादिभिः अनिर्देश्यं तदा चान्यदर्धमात्रान्वितं परम् अविकार्यक्षयं दिव्यं परिणामविवर्जितं तवैतत्परमं रूपं यन्न शक्यं मयोदितुं न चास्येन च तज्जिह्वा ताम्रोष्टाधिभिरुच्यते इन्द्रोऽपि वसवो ब्रह्मा चन्द्रार्कौ ज्योतिरेव च विश्वावासं विश्वरूपं विश्वेशं परमेश्वरं सांख्यवेदान्तवादोक्तं बहुशाखास्थिरीकृतम् अनादिमध्यनिधनं सदसन्न सदेव यत् एकं त्वनेकं नाप्येकं भवभेदसमाश्रितम् अनाख्यं षड्गुणाख्यं च वर्गाख्यं त्रिगुणाश्रयं नानाशक्तिमतामेकं शक्तिवैभविकं परम् सुखासुखं महासौख्यरूपं त्वयि विभाव्यते एवं देवि त्वया व्याप्तं सकलं निष्कलं च यत् अद्वैतावस्थितं ब्रह्मा यच्छद्वैते व्यवस्थितं ये अर्था नित्या ये विनश्यन्ति चान्ये ये वा स्थूला ये च सूक्ष्मातिसूक्ष्माः ये वा भूमो ये अन्तरिक्षे अन्यतो वा तेषां त्वत्त एवोपलब्धिः यच्छामूर्तं यच्छमूर्तं समस्तं यद्वा भूतेष्वेकमेकं च किञ्चित् यद्दिव्यस्तिक्षात्मलेखे अन्यतो वा त्वत्सम्बन्धं त्वत्स्वरैर्व्यञ्जनैश्च इति श्री मार्कण्डेय पुराणे त्रयोविंशोऽध्याये अश्वतर प्रोक्त महासरस्वती स्तवम्। ओम श्री मात्रे सरस्वत्यै नमः।